अथ कीलकस्तव ॐ नमश्चण्डिकायै मार्कण्डेय उवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयःप्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान्मन्त्रणामपि कीलकं सोऽपि क्षेमम् अवबनोति सततं जप्य तत्परः सिद्ध्यन्तु चाटनादीनि कर्माणि सकलन्यपि एतेन स्तुवतं देवीं स्तोत्रवृन्देन भक्तितः न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जप्येन सिद्ध्येत सर्वमुच्चटनादिकं समग्राण्यपि सेत्स्यन्ति लोके शङ्कानुमङ्घरा कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वैचण्डिकायास्तु तच्च गुह्यं चकारस स प्राप्नोति सुपुण्येन तां यथा वह्निमन्त्रिणं सोऽपि क्षेमम् अवबनोति सर्वमेव न संशय कृष्णायं वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्किलां विधायोनां चण्डीं जपति नित्यसा सा सिद्धा सा गणः सोऽथ गन्धर्वो जायते ध्रुवं न चैव पाटवं तस्य भयं कापि न जायते नापमृत्युवसंयाति मृते च मोक्षमाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत य कुर्वाणो विनश्यति ततो ज्ञात्यैव सम्पूर्णमिदं प्रारभ्यते बुधै सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं सदा सनस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यकै भवत्वेव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्यमेव च शत्रुहानि परोमुक्ष्य स्थियते सान किंजनः चण्डिकां हृदयेनापि यस्मरेत् सततं नर हृद्यं कामम् अवबनोति हृदि देवी सदा वसेत् अग्रतोमुं महादेवाकृतं कीलकवारणं निष्कीलं च तथा कृत्वा पठितव्यं समाहितः इति कीलकस्तवः ॐ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते।